श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्भूतिभिः सीदसादनम्। ॐ श्रीमहागणपतये नमः। अतात्मानं शिवात्मानं श्रीरुद्ररूपं ध्यायेत्। शुद्धस्फटिकसङ्काशं त्रिनेत्रं पञ्चवक्त्रकं गङ्गाधरं दशभुजं सर्वाभरणभूषितं। नीलग्रीवं शशाङ्काङ्कं नागयज्ञोपवीतिनं। व्याघ्रचर्मोत्तरीयं च वरेण्यमभयप्रदम्। कमण्डलवक्षसूत्राणां धारिणं शूलपाणिनं। ज्वलन्तं पिङ्गलजटाशिखामुद्योतधारिणं। वृषस्कन्दसमारूढं उमादेहार्तधारिणम्। अमृतेनाप्लुतं शान्तं दिव्यभोगसमन्वितं। दिग्देवतासमायुक्तं सुरासुरनमस्कृतं। नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययम्। सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम्। एवं ध्यात्वा द्विजः सम्यक् ततो यजनमारभेत्। प्रजनने ब्रह्मा तिष्ठतु, पादयोर्विष्णुस्तिष्ठतु, हस्तयोर्हरस्तिष्ठतु, बाह्वोरिन्द्रस्तिष्ठतु, जठरे अग्निस्तिष्ठतु, हृदये शिवस्तिष्ठतु, कण्ठे वसवस्तिष्ठन्तु, वक्त्रे सरस्वती तिष्ठतु, नासिकयोर्वायुस्तिष्ठतु, नयनयोश्चन्द्रादित्यौ तिष्ठेताम्, कर्णयोरश्विनौ तिष्ठेताम्, ललाटे रुद्रास्तिष्ठन्तु, मूर्ध्यादित्यास्तिष्ठन्तु, शिरसि महादेवस्तिष्ठतु, शिखायां वामदेवस्तिष्ठतु, पृष्ठे पिनाकी तिष्ठतु, पुरतः शूली तिष्ठतु, पार्श्वयो शिवाशङ्करौ तिष्ठेताम्, सर्वतो वायुस्तिष्ठतु, ततो बहिः सर्वतो अग्निर्ज्वालामाला परिवृतस्तिष्ठतु, सर्वेष्वङ्गेषु सर्वा देवता यथास्थानं तिष्ठन्तु, मां रक्षन्तु, सर्वान् महाजनान् सहकुटुम्बं रक्षन्तु। शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविश्च मे ज्ञात्रञ्च मे श्रूश्च मे प्रसूश्च मे क्षीरञ्च मे लयश्च मरुतञ्च मे अमृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे अभयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे। नमस्ताराय ताराय नमो नमस्ताराय नमो नमस्ताराय नमो नमस्ताराय नमः। ताराय नमो नमस्ताराय ताराय नमः शम्भवे शम्भवे नमस्ताराय ताराय नमः शम्भवे नमः शम्भवे शम्भवे नमो नमः शम्भवे च शम्भवे नमो नमः शम्भवे च शम्भवे च शम्भवे शम्भवे च मयो भवे च शम्भवे शम्भवे च मयो भवे शम्भव इति शम्भवे।
चमयो भवे मयो भवे चमयो भवे चमयो भवे चमयो भवे च मयो भवे चमयो भवे मयो भवे च नमो नमश्च मयो भवे मयो भवे च नमः मयो भव इति मयः भवे च नमो नमश्च च नमः शङ्कराय शङ्कराय नमश्च च नमः शङ्कराय नमः शङ्कराय शङ्कराय नमो नमः शङ्कराय च शङ्कराय नमो नमः शङ्कराय च शङ्कराय च शङ्कराय शङ्कराय च मयस्कराय मयस्कराय च शङ्कराय शङ्कराय च मयस्कराय शङ्करायेति शङ्कराय च मयस्कराय मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय मयस्कराय च नमो नमश्च मयस्कराय मयस्कराय च नमः मयस्करायेति मयः कराय च नमो नमश्च च नमः शिवाय शिवाय नमश्च च नमः शिवाय नमः शिवाय शिवाय नमो नमः शिवाय च शिवाय नमो नमः शिवाय च शिवाय च शिवाय शिवाय च शिवतराय शिवतराय च शिवाय शिवाय च शिवतराय च शिवतराय शिवतराय च शिवतराय च शिवतराय च शिवतराय च शिवतराय च शिवतराय शिवतराय च नमो नमश्च शिवतराय शिवतराय च नमः शिवतरायेति शिवतराय त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुं शर्दो मारुतं पृक्षयीशिषे त्वं वातैररुणैर्यासि शङ्गयस्त्वं पूषा विदधत्पासि नुत्मना आवो राजानमध्वरस्य रुद्रगुं होतारगुं सत्ययजगो प्रोदस्योः अग्निं पुरातनयज्ञो रचित्ताधिरण्यरूपमवसे कृणुध्वा